వచ్చెను అలమేలు మంగ, వచ్చెను అలమేలు మంగ, ఈ పచ్చల కడియాల పణతి చలంగ. వచ్చెను అలమేలు మంగ, ఈ పచ్చల కడియాల పణతి చలంగ. వచ్చెను అలమేలు మంగ, ఈ పచ్చల కడియాల పణతి చలంగ. వచ్చెను అలమేలు పూని శృంగారవతులు వే स्थल नित्यवास रसिकां तत्क्षान्ति संवर्धिनी पद्मालंकृत पाणि पल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादि गुणोज्ज्वला पद्मावती पाहि अलमेल मंगा पद्मनाभ प्रिया अलमेल मंगा पद्मोद्भवा पाहि अलमेल मंगा पद्मालया पाहि अलमेल मंगा अलमेल मंगा पाहि हरि प्रिये अलमेल मंगा पाहि मां पाहि अलमेल मंगा
वा क्रुद्धः परो वप मन्युना यदवर्त्या यत्ते मन्युपरोक्तस्य पृथिवी मनुदध्वसे मेदिनी देवी वसुन्धरा स्याद्वसुधा देवी वासवी देवी हिरण्यगर्भिणी देवी प्रसोदरी समुद्रवती सावित्री हनो देवी मह्यकी इंद्रपत्नी व्याजनी सुरसित इह सोपरिधत्तंगाया सान्द्र करुणा पाहि अलमेल मंगा साधु परिपालिनी अलमेल मंगा पाहि हरि प्रिये अलमेल मंगा पाहि मां पाहि अलमेल मंगा तदा विष्णुरुगाय विचक्रमे दिवं पृथिवी मन्तरिक्षं तच्छ्रोणयति श्रवयच्छमाना यज्ञश्लोकं यजमानाय कृण्वति गृणाहे भवति सवितराधिपत्यै पयस्वतिरन्तिराशानो अस्तु ध्रुवादिशां वैष्णवपात्म्यघोरा शेषाना सहसो यामनोता मातरेष्वोतवायुः सन्धुवान वाता अभिनो गृणन्तु वेष्टाम्भो देवधरुणः पृथिव्या अस्येषाना जगतो विष्णुपत्नी शन्नो मित्रशं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः मने नमस्ते वायो प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः शन्नो मित्रशं वरुणः शन्नो भवत्
त्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावेत् तद्वक्तारमावीत् आवेन्माम् आवीद्वक्तारम् ॐ शान्ति शान्ति शान्तिः सहना भवतु सनो भुनक्तु वीर्यङ्करवावहै तेजस्विनावधितमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः नमो वाचया चोदिता या चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्द्रकृद्भ्यो मन्द्रपदेभ्यो मामृषयो मन्द्रकृतो मन्द्रपदयः परादुर्मामृषेन् मन्द्रकृतो मन्द्रपदें परादां वैश्वदेवीं वाचमध्यासगं शिवामदस्तां तुष्टां देवेभ्यः शर्म मे द्यौ शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात् अहमिदमुपस्तरणमुपस्तृण उपस्तरणं मे प्रजाये पशूनां भूयासुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापानो मृत्योर्मापादं प्राणापानो मामाहाशिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगं शुश्रूषेण्याय मनुष्येभ्यस्तं मा देव अवन्तु शोभाये पितरो न मदन्तु ॐ शान्ति शान्ति शान्तिः तत्संयोरावृणीमहे दातुं यज्ञाय दातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्ना अस्त्वद्विपदे चतुष्पदे ॐ शान्ति शान्ति शान्तिः नो वातः पवतां मातरिश्वशन्नस्तपतु सूर्यः निशम्भवन्तु नः सुखं रात्रे प्रतिधीयताम् नो व्युच्छतु शमादित्य उदेतु नः शिवानः चन्द्रमा भव सुमृडेका सरस्वती माते व्योम सन्दृशी स्वमद्वास्त्वमन्तो भूयास्ममावास्तो छिष्मह्यवास्तस्य भूयात् योऽस्मान्
वेष्टयं च भयं विष्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्मम प्रतिष्ठायाश्चिस्मह्य प्रतिष्ठः स भूयाद्योऽस्मान् द्वेष्टियं च भयं विष्मः आवातवाहि भेषजं विवातवाहि यद्रपः स्वगं हि विश्वभेषजो देवानां धूत ईयसे द्वाविमो वातो वात आसिन्धो रापरावतः दक्षं मे अन्य आवातु परा न्यो वातु यद्रपः यददो वात ते गृहे मृतस्य निर्हितः ततो नो देहि जीवसे ततो नो देहि भेषजम् ततो नो मह आवह वात आवातु भेषजम् शम्भूर्मयो भूर्नो हृदे प्रण आयुगुंशितारिषत् तस्य गृहासितं त्वा प्रपद्ये सगुसास्वः सहयन्मे अस्ति तेन प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भूर्भुवः सुवः प्रपद्ये वायुं प्रपद्येनार्ताम् देवतां प्रपद्ये श्मानमाघनं प्रपद्ये प्रजापतेर्ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् उर्वन्तरं बृहदग्नयः पर्वताश्च ययावतः स्वस्या स्वस्तिमान्तया स्वस्त्या स्वस्ति मानसानि प्राणापानो मृत्योर्मापातं प्राणापानौ मामाहाशिष्टं मयि मेधाम् मयि प्रजाम् मयि अग्निस्तेजो दधातु मयि मेधाम् मयि प्रजाम् मयीन्द्र इन्द्रियं दधातु मयि मेधाम् मयि प्रजाम् मयि सूर्यो दधातु जुभिरक्तुभिः परिपातमस्मान्नरिष्टेभिरश्विना सौभगेभिः नो मित्रो वरुणो मामहन्त मदितिः सिन्धु पृथिवी उत द्यौः कयानश्चित्र आभुवदूति सदा वृद्धः सखा कया सचेष्टया वृता त्वा सत्यो मदानाम् मगंहिष्ठो मत्सदन्धसः अभीषु नः सखीनामपिता जरितॄणाम् वयस्सु पर्णा उपसेदुरिन्द्रम् प्रियमेधाऋषयो नाधमानाः अपध्वान्तमो हि पूर्धिदक्षर्ममुग्ध्यस्मान् निधयेव बद्धान् नो देवीरभीष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः ईशाना वार्याणाम् क्षयन्तेश्चर्षणीनाम् अपोयाचामि भेषजम् सुमित्रा न आप ओषधयः सन्तु
दुर्मित्रास्तस्मै भूयासुर्योऽस्मान् द्वेष्टियं च भयं विष्मः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातना हेरणाय चक्षसे यो शिवतमोरसस्तस्य भाजयते गणः उशतीरिव मातरः तस्मा अरङ्गमामवयस्य क्षयाय जिन्वथा आपो जनयथा च नः पृथिवी शान्ता साग्निना शान्ता सामे शान्ता सुजगुं समयतो अन्तरिक्षगं शान्तं तद्वायुना शान्तं तन्मे शान्तगं शुचगं शमयतो शान्ता सादित्येन तेन शान्ता सामे शान्ता सुजगुं समयतो पृथिवी शान्तिरन्तरिक्षगं शान्तिर्द्यौ शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौ शान्तिरजा शान्तिराश्वः शान्तिः पुरुषः शान्तिर् ब्रह्म ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः याहगुं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनुतिष्ठन्तु मामागे श्रेश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहासिषुः उदायुषा स्वायुषो दोषधीनागं रसेनोत्पर्जन्यस्य सुष्मेणोदस्थाममृतागं मनो तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदशतं जीवेम शरदशतं नन्दाम शरदशतं मोदाम शरदशतं भवाम शरदशतगुं शृणवाम शरदशतं प्रब्रवाम शरदशतमजीतास्याम शरदशतं योक् च सौर्यं दृशे य उदगान् महतोर्नवात् द्विभ्राजमानः शरीरस्य मध्या समावृषभो लोहिताक्षसूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणश्चोदन्यसि ब्रह्मण आनेस्थो ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मणा महेधारितमेनेन महदन्तरिक्षं दिवं दाधार पृथिवी गुंसदेवां यदहं वेद तदहं धारयामि मामद्वेदोऽधिविस्रसत् मेधा मनीषे मा विशतागं
समीचीभूतस्य भव्यस्यावरुध्ये सर्वमायुरयाणि सर्वमायुरयाणि आभिर्गेर्भिर्यततो नवो नमाप्यायय हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अधते स्यामा ब्रह्म प्रावादिष्मतन्नो माहासीत् ॐ शान्ति शान्ति शान्तिः श्यामः वर्णस्वरः मात्राबलम् कामसन्तानः युक्तस्येक्षाध्यायः सहनौ यशः सहनो ब्रह्मवर्चसम् अथातः सगंहिताय उपनिषदं व्याख्या स्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् तामहासंहिता यत्याचक्षते अथाधिलोकम् पृथिवीपूर्वरूपम् गौरुत्तररूपम् आकाशसन्धिः वायुस्सन्धानम् इत्याधिलोकम् अथाधिज्योतिषम् अग्न्यः पूर्वरूपम् आदित्य उत्तररूपम् आपसन्धिः वैद्युतः सन्धानम् इत्याधिज्योतिषम् अथाधिविद्यम् आचार्यः पूर्वरूपम् अन्ते वास्युत्तररूपम् विद्यासन्धिः प्रवचनगम् सन्धानम् इत्याधिविद्यम् अथाधिप्रजम् माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगम् सन्धानम् इत्याधिप्रजा अथाध्यात्मम् अधराहनः पूर्वरूपम् तराहनुरुत्तररूपम् वाक्सन्धिः वासन्धानम् इत्याध्यात्मम् महासगंहिताः य एवमेतामहासगुंहिता व्याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यश्छन्दसामृषभो विश्वरूपः छन्दोऽभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया आस्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा आभ्याम् भूरि विश्रुवम् ब्रह्मण कोसोऽसि मेधया पिहितः श्रुतम् मे गोपाया आवहं देवदम्बाना कुर्बाणाचीरमात्मनः आसागुंसि मम गावश्च नपाणे च सर्वदा ततो मे श्रियमावह मशाम् पशुभिः सह स्वाहा आमायन्द ब्रह्मचारिण स्वाहा यशो जने सा निस्वाहा श्रेयानवस्य सोऽसानि स्वाहा हन्त्वा भगप्रविशानि स्वाहा समाभग प्रविश स्वाहा तस्मिन् सहस्रशाखे भगाहं द्वयमृजे स्वाहा यथापः प्रवतायन्ति यथा मासार्जन एवं मां ब्रह्मचारिणः धातरायं सर्वतः स्वाहा प्रतिवेशोऽसि भाहि प्रमापद्यस्व भूर्भुवस्व भरिदिवा एतास्तिस्रो व्याहृतयः तासामुहस्मैतान् चतुर्थी महाजमस्य प्रवेदयते वह इति ब्रह्मा स आत्मा अन्या देवता भूरि
भूरिति वा अयं लोकः इत्यन्तरिक्षम् सुवरित्यसौ लोकः इत्यादित्याः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः स्वरित्यादित्याः इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिर्गुंषि महीयन्ते भूरिति वार्चः भुव इति सामानि सुवरिति यजुगुंषि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते भाव एताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः आयो वेद वेद ब्रह्मा वेस्मै देव बलिमा वहन्ति स एषोऽन्तर्हृदय आकाशः नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके एष स्तन इवावलम्बते ऐन्द्रयोनिः यत्रासौ केशान्तो विवर्तते यपोह्यशीर्षकपाले भूरित्यग्नौ प्रतिष्ठति भुव इति वायौ परित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मप्राणानामं मन आनन्दम् शान्तिसमृद्धममृतम् इति प्राचीनयोर्योपास्व पृथिव्यन्तरिक्षं द्यौर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मम् प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रम् मनोवाक्त्वक् कर्ममागुंसज्ञस्नावास्ति मज्जा एतदधिविधाय ऋषिरवोचत् पाङ्गं वा इदगुं सर्वम् पाङ्क्तेनैव पाङ्क्तग् स्पृणोतीति ओमिति ब्रह्मा ओमितीदगम् सर्वम् ओमित्येतदनुहृदिः स्म वा अप्यश्रावयेत्याश्रावयन्ते ओमिति सामानि गायन्ति ओगुं सोमिति शस्त्राणि जगुंसन्ति ओमित्यध्वर्युः प्रतिगरम् प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्ष्यन्नाह ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति हृदञ्च स्वाध्याय प्रवचने च सत्यञ्च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च यमश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रञ्च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषञ्च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय
प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तप इति तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने एवेति नाको मौद्गल्यः तद्धितपस्तद्धितपः अहं रक्षस्य रेरिव कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिने स्वमृतमस्मि द्रविणगं सवर्चसं सुमेधामृतोक्षितः इति त्रिशङ्कोर्वेदानुवचनम् वेदमनोचाचार्यो देवासिनमनुषास्ति सत्यं वद धर्मञ्चरा स्वाध्यायान्मा प्रमदः आचार्याय प्रियं धनमाहृत्य प्रजातन्त्वं मा व्यवत्सेत्से सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्यैन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यम् देवपितृकार्याभ्याम् न प्रमदितव्यम् मातृदेवो भव देवो भव आचार्यदेवो भव यथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चास्मच्छ्रेयागुंसो ब्राह्मणाः तेषां दयासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् प्रियादेयम् धिया देयम् संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् तत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलेक्षा धर्मकामास्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेधाः अथाभ्याख्यातेषु ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलोक्षा धर्मकामास्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेधाः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचेतदुपास्यम् शन्नो मित्रः शं वरुणः षण्णो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्वक्तारमावीत् आवीन्मा आवीद्वक्तारम् ॐ शान्ति शान्ति शान्तिः మేడం గంధము పూసే వేలె కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా గంధము పూసే వేలె కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా
అపురూపమా అద్దము చూచే వేలే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా దగ్గరి కన్నుల కంటే కమలము ఘనమా గద్దరి కన్నుల కంటే కమలము ఘనమా గంధము పూసే వేలే కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా బంగారు విట్టే వేలి పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చినా బంగారు విట్టే వేలే పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చినా ఉంగరాలేటికి నీ ఒడికప్పు వేళ ఉంగరాలేటికి నీ ఒడికప్పు వేళ పెంగళి మణులోని వేలిగోర బోలున పెంగళి మణులోని వేలిగోర బోలున గంధము పూసే వేలే కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా సవరమేటికి నే జడియు నీ నెరులకు సవరము నీ కొప్పు సరివచ్చిన సవరమేటికి నే జడియు నీ నెరులకు సవరము నీ కొప్పు సరివచ్చిన ఇవల జవులు నీకు నేలే వెంకటపతి సవరని తెమ్మోవి సవి కంటేనా ఇవల జవులు నీకు నేలే వెంకటపతి సవరని కెమ్మోవి సవి కంటేనా గంధము పూసే వేలే కమ్మని మేనా